श्रीगुरुभ्यो नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अस्माकं नमस्ते अङ्गीकरणीयम्। आमाम्। वदतु भोः। नमस्कारः सर्वेभ्यः। अहं तु पूर्वमेव उक्तवान्। अहं तत्र रजिस्ट्रेशन् कुर्वती आसम् तस्याः, अतः किञ्चित् समयः भवति। अस्तु अस्तु अस्तु। वदतु, इदानीम् आरभ्यते। तत्र अत्र एतस्य मङ्गलश्लोकम् अत्र विद्यमानमेव अहं वदामि यदा एतस्य विवरणस्य आरम्भं करोमि। सामान्यतः मङ्गलाचरणम् इति देवतास्तुतिः इति क्रियते सामान्यरूपेण, यथा वयं काव्येषु पश्यामः। तत्र रघुवंशे वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति तत्र पार्वती परमेश्वरयोः स्तुतिः कृता। सामान्यरूपेण एवं देवतास्तुतिः क्रियते, अथवा गुरोः स्तुतिः क्रियते, अथवा यस्य कस्यापि महापुरुषस्य स्तुतिः क्रियते इति एवं क्रमः। किन्तु अत्र एषः कविः क्षेमेन्द्रः विवेकस्य स्तुतिं कृतवान्। तदेव वयम् आदौ पश्यामः। प्रशान्ताशेषविघ्नाय दर्पसर्पापसर्पणात् सत्यामृतनिधानाय स्वप्रकाशविकासिने संसारव्यतिरेकाय हृतोत्सेकाय चेतसः प्रशमामृतसेकाय विवेकाय नमो नमः इति अत्र मङ्गलश्लोकः। अत्र दर्पदलनम् इति एतत् काव्यम् एतद् वस्तुतः तथा प्रसिद्धं नास्ति, अतः एव अत्र व्याख्यानमपि नास्ति। प्रसिद्धं नास्ति इत्युक्ते सामान्यतः काव्यं ये पठन्ति तैः पञ्चमहाकाव्यानि पठ्यन्ते, तथैव अन्यान्यपि कानिचन काव्यानि पठ्यन्ते, किन्तु दर्पदलनम् इत्यस्य पठनम्, अध्ययनं, पाठनम् इति सामान्यरूपेण कुत्रापि पाठ्यक्रमे न भवति। तेन कारणेन किञ्चित् अप्रसिद्धम् एतत्, किन्तु सुन्दरमस्ति। एतस्य कविः क्षेमेन्द्रः इति, सोऽपि प्रसिद्धः एव। यद्यपि एतत् काव्यम् अप्रसिद्धं, तथापि एतस्य कविः क्षेमेन्द्रः प्रसिद्धः। सः कथं प्रसिद्धः इत्युक्ते तेन अन्यान्यपि कानिचन काव्यानि रचितानि, किन्तु अलङ्कारशास्त्रस्यापि ग्रन्थाः तेन रचिताः। महोदय, मुकुन्दमाला अपि तेन विरचितं वा? मुकुन्दमाला स्तोत्रम्। मुकुन्दमाला इति न जानामि। कुलशेखराल् ओ महाराज दक्षिणभागस्य कुलशेखरः। तेन अन्यानि कानिचन काव्यानि रचितानि, किन्तु तस्य प्रसिद्धिः वस्तुतः अलङ्कारशास्त्रग्रन्थद्वारा। तेन अलङ्कारशास्त्रस्य ये ग्रन्थाः रचिताः तत्रापि मुख्यमस्ति औचित्यविचारचर्चा इति। तत्र अलङ्कारशास्त्रे अनेके सम्प्रदायाः सन्ति, तत्र एकस्य सम्प्रदायस्य एषः प्रवर्तकः अस्ति स्वयम् इति कारणेन सः प्रसिद्धः। किन्तु तस्य एतत् काव्यं तथा प्रसिद्धं नास्ति, किन्तु सुन्दरमस्ति इति कारणेन एतत् पठामः इति मया चिन्तितम्। अत्र एतस्य काव्यस्य विषयः कः इत्युक्ते, यथा तत्र नाम अस्ति दर्पदलनम् इति। दर्पस्य दलनं, दलनम् इत्युक्ते नाशनं, चूर्णीकरणम् इत्यर्थः। अहङ्कारस्य नाशनम् इत्येव अत्र एतस्य काव्यस्य विषयः। कीदृशस्य अहङ्कारस्य इत्युक्ते तदग्रे सः वदति, कस्मिन् कस्मिन् विषये जनानाम् अहङ्कारः भवितुमर्हति इति। अग्रे एकस्मिन् श्लोके वदति, कुलं, वित्तं, श्रुतं, रूपं, शौर्यं, दानं, तपः इत्येवं मुख्यरूपेण एतेषु सप्तसु विषयेषु मनुष्याणाम् अहङ्कारः भवितुमर्हति इत्युक्त्वा तस्य एकैकस्यापि अहङ्कारस्य खण्डनं सः करोति। कथं करोति इत्युक्ते दृष्टान्तद्वारा। एकं तु तस्य अहङ्कारस्य खण्डनार्थं शास्त्रीयम् आधारं कुत्रचित् दर्शयति, कुत्रचित् दृष्टान्तद्वारा तत् करोति। इत्युक्ते प्राचीनां कथां स्वीकृत्य
अहङ्कारस्य असारत्वं कथम् इति सः दर्शयति। वयं तत्सर्वं तस्य अहङ्कारस्य नाशनसन्दर्भे वयमग्रे पश्यामः। एवं रीत्या एतेषां विशेषरूपेण सप्तविधानाम् अहङ्काराणां नाशनं करोति। पुनः एतस्य काव्यस्य स्वीकरणस्य अन्यदेकं कारणं किम् इत्युक्ते तत्र भाषा सम्यक् अस्ति इति। सामान्यतः महाकवीनां तु भाषा सम्यगेव भवति। तत्र आर्षकाव्यं वयं पूर्वं यत् पठितवन्तः रामायणं महाभारतं, तत्र महाभारते सावित्र्युपाख्यानं तथैव रामायणे कच्चित् सर्गः इति, तत्र कदाचित् आर्षप्रयोगाः भवितुमर्हन्ति, किन्तु एतेषु काव्येषु तादृशाः आर्षप्रयोगाः न भवन्ति। आर्षप्रयोगाः इत्युक्ते अपाणिनीयाः प्रयोगाः, ते प्रयोगाः तैः कृताः किन्तु अस्माभिः कर्तुं न शक्याः, तादृशाः प्रयोगाः। वयम् अपशब्दाः इति न वदामः, किन्तु ऋषिभिः प्रयुक्ताः शब्दाः ऋषीणां प्रयोगाः इति वदामः। इत्युक्ते अस्माभिः न प्रयोक्तव्याः, तादृशाः प्रयोगाः अपि तत्र अनेके लभ्यन्ते। अतः एतदस्माभिः प्रयोक्तव्यं वा न वा इति कदाचित् तत्र भ्रमः भवितुमर्हति तेषु आर्षकाव्येषु। किन्तु एतस्मिन् काव्ये तथा कापि समस्या नास्ति। एषः उत्तमः विद्वान् अपि, यतोहि अलङ्कारशास्त्रस्यापि ग्रन्थं रचितवान्, तथैव छन्दशास्त्रस्यापि ग्रन्थं रचितवान्। एवम् अनेकेषु शास्त्रेषु कदाचित् व्याकरणशास्त्रस्यापि ग्रन्थः स्यात्, किन्तु इदानीं न उपलभ्यते इति वदन्ति। एवम् अनेकान् ग्रन्थान् रचितवान्, अतः एषः तु महान् विद्वान् एव। अतः अत्र शब्दाः तु शुद्धाः शब्दाः भवन्ति, व्याकरणशुद्धाः शब्दाः भवन्ति। अपि च बहूनां शब्दानां प्रयोगं करोति, बहूनाम् इत्युक्ते बहुविधानां शब्दानाम्। अतः अस्माकं शब्दसम्पत्तिरपि वर्धते तेन इति एवम् अनेकैः कारणैः एतत् काव्यं स्वीकृतम्। अत्र 7 अध्यायाः सन्ति। पूर्णतया महाकाव्यमिति वयं वक्तुं न शक्नुमः, यतोहि महाकाव्यस्य लक्षणे न्यूनातिन्यूनम् 8 अध्यायाः भवेयुः इति अस्ति, किन्तु तत्र आहत्य 7 अध्यायाः एव सन्ति। इति कारणेन महाकाव्यं न 7 अध्यायेषु आहत्य 600 श्लोकाः भवन्ति। वयं कियत् पठितुं शक्नुमः इति न जानीमः। एवं पठन्तः अग्रे गच्छामः, पश्यामः। अपि तु अत्र अन्यः एकः विषयः, इदानीं कालिदासादीनां काव्यानि पश्यामः चेत् तत्र अवगमने किञ्चित् कष्टं भवितुमर्हति। व्याख्यानेन विना अवगन्तुं किञ्चित् कष्टं। भाषा किञ्चिदिव प्रौढा भवति तत्र। तथैव अन्येषां कवीनां भारविः, माघः, भोजः इत्यादीनां कवीनाम् इतोपि किञ्चित् प्रौढं भवति। व्याख्यानेन सह अपि कदाचित् वयं झटिति अवगन्तुं न शक्नुमः, किन्तु एतस्मिन् काव्ये सः क्लेशः नास्ति। यथा वयं रामायणे सारल्यम् अनुभवामः, महाभारतेपि यथा वयं सारल्यम् अनुभूतवन्तः पूर्वं। तत्र पूर्वं यदा महाभारतं रामायणं च पठितं तदा तत्र यथा श्लोकाः सरलाः आसन् तथैव अत्रापि श्लोकाः सरलाः सन्ति। अतः वयं आरम्भे किञ्चित् मन्दगत्या पठामः, किन्तु अग्रे कदाचित् एकस्यां कक्षायां 20 श्लोकान् अपि पठितुं शक्नुमः, सरलाः सन्ति इति कारणेन। इति एतावत् एतस्य काव्यस्य सामान्यं स्वरूपं। विशिष्टं स्वरूपं वयं पठन्तः एव ज्ञातुं शक्नुमः। तत्र आरम्भे यथा मया पूर्वम् उक्तं, मङ्गलश्लोकरूपेण विवेकस्य स्तुतिः कृता। विवेकः कीदृशः इति। विवेकस्य किमर्थम् अत्र स्तुतिः कृता इत्युक्ते एतस्य काव्यस्य मुख्यं लक्ष्यं किम् इति चेत् दर्पस्य दलनं। दर्पस्य दलनम् अन्ततो गत्वा केन द्वारा भवति इत्युक्ते विवेकद्वारा भवति। अन्ततो गत्वा दर्पस्य नाशः विवेकद्वारा एव करणीयः। इत्युक्ते यस्य अहङ्कारः नाशनीयः
तस्मिन् विवेकम् उत्पाद्य एव तस्य अहङ्कारः नाशयितुं शक्यः। इत्युक्ते इदानीं मयि विद्यमानः अहङ्कारः यदि नश्येत् तर्हि मयि विवेकः उत्पद्येत। अतः अहङ्कारस्य नाशः विवेकद्वारा एव भवति इति कारणेन अत्र विवेकस्य स्तुतिः कृता। तत् पश्यामः आदौ। प्रशान्ताशेषविघ्नाय दर्पसर्पापसर्पणात् सत्यामृतनिधानाय स्वप्रकाशविकासिने संसारव्यतिरेकाय हृतोत्सेकाय चेतसः प्रशमामृतसेकाय विवेकाय नमो नमः। एतत् युग्मम् इत्युक्तं। युग्मम् इत्युक्ते द्वयोः श्लोकयोः एकान्वयः भवति। इत्युक्ते एकस्मिन् श्लोके पूर्णः अन्वयः न भवति। इत्युक्ते एकस्मिन् श्लोके वाक्यं सम्पूर्णं न भवति। श्लोकद्वये मिलित्वा वाक्यं सम्पूर्णं भवति। तथा यदि द्वयोः श्लोकयोः एकं वाक्यं पूर्णं भवति तर्हि तत् युग्मम् इत्युच्यते। तथैव अहं सर्वाणि नामानि विस्मृतवान् इदानीं। त्रिषु श्लोकेषु यदि एकं वाक्यं पूर्णं भवति तादृशमपि कदाचित् भवितुमर्हति। 4 श्लोकेषु कदाचित् एकं वाक्यं पूर्णं भवेत्, कदाचित् 5 वाक्येषु अथवा अधिकेषु वाक्येषु पूर्णं भवेत्। अत्र तु द्वयोः श्लोकयोः एकं वाक्यं पूर्णं भवति। अत्र ये शब्दाः उक्ताः ते सर्वेपि विवेकाय इत्यस्य विशेषणरूपेण उक्ताः। तत्र दर्पसर्पापसर्पणात् इति प्रायः एकं पदं विहाय अन्यत् सर्वं विवेकाय इत्यस्य विशेषणं। विवेकाय नमो नमः। कीदृशाय विवेकाय नमो नमः? तत्र विवेकः कीदृशः विवक्षितः अत्र इति चेत् प्रशान्ताशेषविघ्नाय, येन अशेषाः विघ्नाः प्रशान्ताः भवन्ति अथवा विघ्नाः अशेषतया प्रशान्ताः भवन्ति, तादृशः भवति विवेकः इति। इत्युक्ते विघ्नाः सम्पूर्णतया प्रशान्ताः भवन्ति। प्रशान्ताः भवन्ति इत्युक्ते नष्टाः भवन्ति इति। येन द्वारा अशेषाः विघ्नाः इत्युक्ते सर्वेपि विघ्नाः प्रशान्ताः नष्टाः भवन्ति, तादृशः भवति विवेकः। अतः प्रशान्ताशेषविघ्नाय विवेकाय। अशेषाः विघ्नाः अशेषविघ्नाः, प्रशान्ताः अशेषविघ्नाः, येन सः प्रशान्ताशेषविघ्नः। अत्र बहुव्रीहिसमासः करणीयः, यतोहि प्रशान्ताशेषविघ्नाय इति विवेकाय इत्यस्य विशेषणम् इति कारणेन तत्र एतेषु प्रायः सर्वेष्वपि शब्देषु बहुव्रीहिसमासः एव करणीयः भवति। प्रशान्ताः अशेषविघ्नाः, येन सः प्रशान्ताशेषविघ्नः, तस्मै प्रशान्ताशेषविघ्नाय विवेकाय नमः। पुनः कीदृशाय? सत्यामृतनिधानाय। ततः पूर्वम् अन्यदेकं पदम् अस्ति दर्पसर्पापसर्पणात् इति। तत् एतस्य विशेषणं न। इदानीं वयं केवलं विशेषणानि स्वीकुर्मः। विवेकाय किमर्थं नमस्करोमि इत्यस्य कारणं तत्र उच्यते, दर्पसर्पापसर्पणात् इति। तत् कारणम् अग्रे पश्यामः। इदानीम् अन्यद् विशेषणं सत्यामृतनिधानाय। सत्यम् इति यत् अमृतमस्ति तस्य निधानं। निधानम् इत्युक्ते आश्रयस्थानम् इत्यर्थः। निधीयते अत्र इति निधानम्। निधीयते इत्युक्ते स्थाप्यते इति। इत्युक्ते आश्रयस्थानं। तत्र यथा आङ्ग्लभाषायां कण्टेनर् इति वदामः तथा, तदेव निधानम् इति। सत्यम् इति यत् अमृतमस्ति, सत्यमेव अत्र अमृतम्। तस्य अमृतस्य आश्रयस्थानम् अस्ति विवेकः। इत्युक्ते सत्यमपि विवेकम् आश्रित्य भवति। सत्यमिति यदमृतमस्ति तस्य आश्रयस्थानम् इत्यस्य अर्थः कः? सत्यम् अपि विवेकम् आश्रित्य भवति।
इत्युक्ते विवेकः अस्ति चेदेव सत्यस्य प्राप्तिः अथवा सत्यस्य साक्षात्कारः भवति इति कारणेन सत्यस्यापि आश्रयः भवति विवेकः। अतः सत्यामृतस्य निधानं यत् तादृशाय विवेकाय। अत्र तु बहुव्रीहिसमासः नास्ति, अत्र तत्पुरुषसमासः एव। सत्यम् इति अमृतम् अथवा सत्यम् एव अमृतं सत्यामृतम्। सत्यामृतस्य निधानं सत्यामृतनिधानम् इति तत्र षष्ठी तत्पुरुषः पुनः। तस्मै सत्यामृतनिधानाय। अत्र पश्यन्तु, विवेकः इति पुंलिङ्गशब्दः, किन्तु सत्यामृतनिधानम् इति नपुंसकलिङ्गशब्दः। किमर्थम् इत्युक्ते तत्र निधानम् इति शब्दः नियतलिङ्गः अस्ति, नित्यनपुंसकलिङ्गशब्दः। पुनः तत्र तत्पुरुषसमासः इति कारणेन उत्तरपदस्य यत् लिङ्गं भवति तदेव लिङ्गं समस्तपदस्यापि। अतः तत्तु सत्यामृतनिधानम् इति नपुंसकलिङ्गे एव भवति। यद्यपि विवेकः इत्यस्य विशेषणं तथापि नपुंसकलिङ्गे एव भवति। एवञ्च सत्यामृतनिधानाय विवेकाय। अनन्तरं स्वप्रकाशविकासिने। विवेकस्य विकासः केन भवति इत्युक्ते स्वप्रकाशेन। यत् स्वप्रकाशेनैव विकसति सः स्वप्रकाशविकासी। तस्मै स्वप्रकाशविकासिने। तत्र इदानीं कस्यचित् किञ्चित् विवेकः अस्ति इति चिन्तयन्तु। तस्य विवेकस्य विकासः कथं भवति? तेन विवेकेनैव भवति। इत्युक्ते तस्य विवेकस्य विकासार्थम् अन्यत् किमपि नापेक्षितं। विवेकस्य विकासः स्वयं विवेकेनैव भवति। अत एव विकासिने इति। स्वस्य प्रकाशेनैव विवेकः विकसति इत्युक्ते विस्तारं प्राप्नोति अथवा विवेकः इतोपि प्रखरः भवति इति कारणेन सः स्वप्रकाशविकासी अस्ति। स्वस्य प्रकाशः स्वप्रकाशेन विकसति इति स्वप्रकाशविकासी इति तत्र किम् उपपदसमासः। स्वप्रकाशविकासिन् इति नकारान्तशब्दः एषः। स्वप्रकाशविकासी, स्वप्रकाशविकासिनौ, स्वप्रकाशविकासिनः इत्येवं रूपाणि। एवञ्च स्वप्रकाशविकासिने विवेकाय नमः इति। अत्र एकैकमपि विशेषणम् अर्थपूर्णम् अस्ति। इत्युक्ते विवेकस्य एकैकं स्वभावं दर्शयति एकैकमपि विशेषणम्। एतस्य काव्यस्य तदपि एकं वैशिष्ट्यं। तत्र बहुत्र विशेषणानि अतीव सार्थकतया प्रयुक्तानि भवन्ति। अत्र तु विवेकस्य यानि यानि विशेषणानि उक्तानि तानि सर्वाण्यपि अतीव सार्थकानि, इत्युक्ते अर्थपूर्णानि विशेषणानि। अनन्तरं संसारव्यतिरेकाय। संसारस्य व्यतिरेकः अस्ति विवेकः। संसारः इत्युक्ते तत्र दुःखेन कष्टेन युक्तं यत् जगत् अस्ति अथवा युक्तः यः प्रपञ्चः अस्ति तादृशः प्रपञ्चः संसारः इति अत्र विवक्षितः। तादृशस्य संसारस्य व्यतिरेकः। व्यतिरेकः इत्युक्ते विरोधी इत्यर्थः। इत्युक्ते तेन एतस्य तात्पर्यं किं? विवेकेन संसारे विद्यमानाः ये दोषाः तेभ्यः दोषेभ्यः जनाः मुक्ताः भवन्ति इति कारणेन संसारव्यतिरेकी अस्ति विवेकः। अतः एतादृशाय संसारव्यतिरेकाय विवेकाय। अत्र तु विग्रहवाक्यं संसारस्य व्यतिरेकः संसारव्यतिरेकः इति। संसारस्य विरोधी अथवा संसारस्य विरुद्धः इति वा तात्पर्यम्। विग्रहवाक्यं तु संसारस्य व्यतिरेकः इति। तस्मै विवेकाय नमः। हृतोत्सेकाय चेतसः। चेतसः हृतोत्सेकाय। विशेषणम् एकमेव किन्तु तत्र पदद्वयम् अस्ति। चेतसः उत्सेकः येन हृतः सः चेतसः
हृतोत्सेकः। चेतसः उत्सेकः, उत्सेकः इत्युक्ते अहङ्कारः। चेतः इत्युक्ते मनः, तत्तु प्रसिद्धमेव। यथा मनः इति शब्दः तथैव चेतः इत्यपि, चेतः चेतसि चेतांसि। चेतसः उत्सेकः येन हृतः, हृतः इत्युक्ते नाशितः, अपहृतः, नाशितः, अपनीतः, तादृशः भवति विवेकः। इत्युक्ते मनसि विद्यमानः उत्सेकः अहङ्कारः विवेकेन नाशितः भवति इति कारणेन एषः विवेकः चेतसः हृतोत्सेकः। अतः चेतसः हृतोत्सेकाय विवेकाय नमः। अनन्तरं प्रशमामृतसेकाय। प्रशमः इत्युक्ते प्रशान्तिः, अर्थात् शान्तिरेव। प्रशमः एव अमृतं। तत्र पूर्वं यथा सत्यमेव अमृतम् इत्युक्तं तथैव अत्र प्रशमः एव अमृतम्। इत्युक्ते यथा सत्यम् अमृतस्वरूपं तथैव प्रशमः शान्तिः अपि अमृतस्वरूपा एव, प्रशमः अपि अमृतस्वरूपः एव। अतः प्रशमः इति यत् अमृतं तस्य अमृतस्य सेकः एव विवेकः। सेकः इत्युक्ते सेचनम्। एवञ्च शान्तिरूपं यत् अमृतं तस्य अमृतस्य सेचनरूपेण सेकरूपेण विद्यमानः अस्ति विवेकः। तादृशाय विवेकाय नमः। इत्युक्ते अन्ततो गत्वा शान्तिरपि विवेकद्वारा एव प्राप्यते इति कारणेन एतादृशाय विवेकाय नमः। किमर्थं नमस्करोमि इति चेत् तदेव तत्र प्रथमपङ्क्तौ द्वितीयशब्दः उक्तः खलु, दर्पसर्पापसर्पणादिति। एषः विवेकः दर्परूपस्य सर्पस्य अपसर्पणं करोति इति। एतादृशाः शब्दालङ्काराः तु अत्र यथेष्टं प्राप्यन्ते। तत्र सर्प अपसर्पणं तत्र उभयत्रापि पश्यन्तु, सर्प इति शब्दः तथैव आगतः, किन्तु अर्थसाम्यं किमपि नास्ति, अर्थः तु भिन्नः एव, किन्तु वर्णानाम् आवृत्तिः तथैव जाता अस्ति। सर्प इति शब्दस्य पूर्णतया आवृत्तिः जाता अस्ति। दर्पसर्प इत्यत्र सर्प इति शब्दस्य प्रसिद्धः सर्पः इत्येव अर्थः। दर्परूपः यः सर्पः, किमर्थं सर्पः? सर्पः इत्युक्ते अत्र विषजन्तुः इति तात्पर्येण। दर्पः तादृशः विषजन्तुः इव। अतः दर्परूपः यः सर्पः तस्य सर्पस्य अपसर्पणम्, अपसर्पणम् इत्युक्ते अपनयनं, निवारणम् इति। अतः अपसर्पणम् इत्यत्र सर्प इति पुनः सः शब्दः तथैव आगतः, किन्तु तत् क्रियापदरूपेण। एवञ्च दर्परूपः यः सर्पः तस्य अपसर्पणं करोति एषः विवेकः इति कारणेन तादृशाय विवेकाय नमस्करोमि इति। अतएव दर्पसर्पापसर्पणादिति एषः हेतुः। विवेकाय नमः किमर्थं क्रियते इत्यस्य हेतुः कारणमस्ति। अतः तत्र पञ्चमी विभक्तिः। अन्यत्र सर्वत्र चतुर्थी विभक्तिः। किमर्थम् इत्युक्ते विवेकाय इत्यस्य विशेषणं, सर्वाणि विशेषणानि। एतादृशाय विवेकाय नमो नमः। पुनरेकवारं श्लोकद्वयं पठामि। प्रशान्ताशेषविघ्नाय दर्पसर्पापसर्पणात् सत्यामृतनिधानाय स्वप्रकाशविकासिने संसारव्यतिरेकाय हृतोत्सेकाय चेतसः प्रशमामृतसेकाय विवेकाय नमो नमः इत्युक्त्वा अग्रे किमर्थम् एतस्य काव्यस्य रचनां करोमि इति वदति। क्षेमेन्द्रः सुहृदां प्रीत्या दर्पदोषचिकित्सकः स्वास्थ्याय कुरुते यत्नं मधुरैः सूक्तिभेषजैः। क्षेमेन्द्रः इत्युक्ते अहं क्षेमेन्द्रः इति क्षेमेन्द्रः वदन्नस्ति इदानीं। कीदृशः इति चेत् दर्पदोषचिकित्सकः। अहं तु कश्चन चिकित्सकः अस्मि, इत्युक्ते वैद्यः अस्मि।
किन्तु कस्य रोगस्य चिकित्सां करोमि इति चेत् केवलं दर्परूपः यः रोगः, दर्पः इति यः दोषः अस्ति, दर्परूपः यः दोषः अस्ति तस्य चिकित्सां केवलं करोमि। अतः दर्परूपदोषस्य चिकित्सकः अहमस्मि। तादृशः अहम् इति तत्र अध्याहारः न कर्तव्यः, यतोहि क्षेमेन्द्रः कुरुते इति अस्ति प्रथमपुरुषे। अतः स्वस्य विषये यद्यपि वदति सः, किन्तु अहम् इति तत्र न स्वीकरणीयम्। क्षेमेन्द्रः कुरुते इति। किमर्थं? सुहृदां प्रीत्या। तत्र सुहृदां तत्र प्रीतिनिमित्तं, सुहृदां सन्तोषार्थं, ये सुहृदः सन्ति तेषां सन्तोषार्थं, स्वास्थ्याय, तत्र स्वास्थ्यं नाम किम् इत्युक्ते दर्परूपस्य रोगस्य निवारणमेव तत्र स्वास्थ्यम्। अतः तादृशाय स्वास्थ्याय मधुरैः सूक्तिभेषजैः यत्नं कुरुते, स्वास्थ्याय यत्नं कुरुते। तत्र वैद्यः रोगस्य निवारणं कथं करोति? औषधद्वारा करोति। औषधम् उपयुज्य, औषधं दत्वा रोगस्य निवारणं करोति। अत्रापि इदानीम् औषधं दातव्यं। दर्परूपः यः दोषः अस्ति तस्य दोषस्य औषधम् इदानीं दातव्यं। किन्तु अत्र औषधं किम् इति चेत् सूक्तिः एव। सूक्तिः एव अत्र भेषजम्। भेषजम् इत्युक्ते औषधम् इत्यर्थः। अत्र अन्यत् किमपि, यथा वयं तत्र अरिष्टादिकम् इति वदामः, तादृशम् औषधं न अत्र, अपि तु अत्र सूक्तिः एव औषधम्। दर्परूपस्य दोषस्य निवारणार्थं सूक्तिः एव औषधम्। एवञ्च सूक्तिरूपैः भेषजैः स्वास्थ्याय यत्नं कुरुते इत्युक्ते ये दर्परूपरोगेण पीडिताः सन्ति तेषां स्वास्थ्याय क्षेमेन्द्रः यत्नं कुरुते। इदानीं भेषजं कीदृशं भवति इत्युक्ते औषधं कीदृशं भवति इति चेत् तत्र सामान्यरूपेण सर्वदापि औषधं मधुरमेव भवति इति नास्ति। कदाचित् तिक्तं भवितुमर्हति, आम्लं भवितुमर्हति, कटु भवितुमर्हति। तत्र षडपि रसाः तत्र भवितुमर्हन्ति। लवणं भवितुमर्हति, मधुरमपि कदाचित् भवितुमर्हति। किन्तु सर्वदा मधुरमेव भवति इति नास्ति। किन्तु मया यत् भेषजं दीयते, सूक्तिरूपं भेषजं मया यत् दीयते तत् मधुरमेव। अहं तु तिक्तम् औषधं न ददामि इति आदावेव वदति सः। सूक्तिरूपं भेषजं मया यत् दीयते तत् मधुरम्, अतः मधुरैः सूक्तिभेषजैः इति यद्यपि क्षेमेन्द्रः वदति, अग्रे तेन उच्यमानानि सर्वाण्यपि वाक्यानि मधुराणि न सन्ति, तिक्तानि सन्ति, कटूनि सन्ति। तत्र अस्तु, सर्वमपि इदानीं न वदामि। इत्युक्ते किमपि अहं वक्तुम् इष्टवान् इदानीं। महिलाः कुप्येयुः अहमेतद् वदामि चेत्, अतः अग्रे यदा तदागच्छति तदानीमेव पश्यामः। कथञ्चित् तदानीं तु कोपः भवेदेव, इदानीमेव किमर्थं कोपं जनयामि इति अहं यद्यपि वक्तुम् इष्टवान् तथापि तत् पोस्ट् पोन् कुर्वन् अस्मि। तत्र किन्तु एषः स्वयं वदन् अस्ति, मया यत् सूक्तिरूपं भेषजं यत् दीयते तत् मधुरम् इति। एवञ्च मधुरैः सूक्तिभेषजैः स्वास्थ्याय अयं क्षेमेन्द्रः यत्नं कुरुते, प्रयत्नं करोति इति। अनन्तरम् इदानीं साक्षात् केषु केषु विषयेषु जनानाम् अहङ्कारः भवितुमर्हति इति वदति। कुलं, वित्तं, श्रुतं, रूपं, शौर्यं, दानं, तपस्तथा प्राधान्येन मनुष्याणां सप्तैते मदहेतवः। प्राधान्येन एते सप्त मनुष्याणां मदहेतवः, मदस्य हेतवः, कारणानि।
कानि इति चेत् कुलं, यस्मिन् कुले जन्म प्राप्तं तादृशं कुलम् इत्युक्ते श्रेष्ठे कुले मया जन्म प्राप्तम् इत्येवं रीत्या कुलविषये अहङ्कारः भवितुमर्हति। वित्तं, धनकारणेन अहङ्कारः भवितुमर्हति। श्रुतं, श्रुतम् इत्युक्ते पाण्डित्यं, विद्या इत्यर्थः। विद्याकारणेन अहङ्कारः भवितुमर्हति। रूपं, सौन्दर्यं, तेन कारणेन भवितुमर्हति। शौर्यम् अर्थात् पराक्रमः, तेन कारणेन भवितुमर्हति। दानम् इत्युक्ते दानम् इति तत्र मुख्यरूपेण यद्यत् सत्कार्यं क्रियते तेषु सत्कार्येषु दानम् अत्यन्तं प्रमुखम् इति कारणेन तत् दानम् इति स्वीकृतम्। मुख्यं यत्किमपि एकं स्वीकृतं चेत् तत् सदृशानाम् अन्येषामपि ग्रहणं भवति तत्र इति कारणेन सत्कार्येषु अत्यन्तं प्रधानं दानम् इति कारणेन तत्र दानम् इति स्वीकृतम्। इत्युक्ते यत्किमपि सत्कार्यं भवितुमर्हति तेन कारणेन कदाचित् अहङ्कारः भवितुमर्हति। तथैव तपः, तपः इत्युक्ते आत्मसाधना या कापि भवितुमर्हति, तदपि कदाचित् अहङ्कारस्य कारणं भवितुमर्हति। एवं प्राधान्येन मनुष्याणाम् एते सप्त मदहेतवः, मदस्य हेतवः, मदस्य कारणानि इति एतस्य ग्रन्थस्य विषयः कः इति पूर्वमेव वदति। एतेषां सप्तानाम् अहङ्काराणां दलनं नाशनम् अहं कर्तुमिच्छामि इति तत्र विषयं पूर्वमेव उपस्थापयति। अनन्तरम् अहङ्काराभिभूतानां भूतानामिव देहिनां हिताय दर्पदलनं क्रियते मोहशान्तये। अहङ्काराभिभूतानां भूतानामिव देहिनाम्, अहङ्कारेण अभिभूताः, अभिभूताः इत्युक्ते आवृताः। कीदृशाः ते भवन्ति? भूतानामिव देहिनाम्, देहिनां भूतानामिव। तत्र देहिनां भूतानाम् इत्यस्य कः अर्थः इति वयं विभिन्नैः प्रकारैः स्वीकर्तुं शक्नुमः। इत्युक्ते भूतेन आविष्टाः ये देहिनः भवन्ति, ये जीवाः भवन्ति, तेषां यथा स्थितिः तथा अहङ्कारेण अभिभूतानां स्थितिः भवति इत्यपि तत्र वयं तात्पर्यं स्वीकर्तुं शक्नुमः। तत्र पूर्वमेव मया यथा उक्तम्, एतस्य काव्यस्य व्याख्यानम् इति किमपि नास्ति। अतः कदाचित् केषाञ्चित् शब्दानाम् अर्थः अस्माभिः स्वयम् ऊहनीयः भवति। तत्र प्रसिद्धानि काव्यानि यथा कालिदासस्य रघुवंशं, कुमारसम्भवम्, एवम् अन्येषां यानि प्रसिद्धानि काव्यानि, चम्पूरामायणं, शिशुपालवधं, किरातार्जुनीयं, कादम्बरी इत्येवं प्रसिद्धानि यानि काव्यानि सन्ति, नाटकानि प्रसिद्धानि यानि सन्ति, तेषां तु व्याख्यानानि लभ्यन्ते। किन्तु एतस्य संस्कृतव्याख्यानं किमपि न लभ्यते। अतः एतदपि पूर्वमेव वदामि, तत्र कन्नडं ये जानन्ति ते तु तत्र दर्पदलनम् इति मैसूरुनगरे यः कश्चित् विद्वान् अस्ति, एच्.वि. नागराजराव् इति महान् वैयाकरणः, आलङ्कारिकश्च, व्याकरणे अलङ्कारे च महान् विद्वान्, तेन तस्य कन्नडानुवादः कृतः। कन्नडभाषया अनुवादः लभ्यते। अतः ये कन्नडं जानन्ति, ये कन्नडं पठितुं शक्नुवन्ति अत्र, ते तस्मात् प्रयोजनं प्राप्तुं शक्नुवन्ति। तद्विहाय संस्कृते तु एतस्य व्याख्यानं नास्ति इति वदन्ति विद्वांसः। अतः केषाञ्चित् शब्दानाम् अर्थः अस्माभिः स्वयम् ऊहनीयः भवति। अत्रापि एतस्यापि प्रायः अर्थः एषः स्यात्, यथा भूतेन आविष्टः जीवः यथा पीडितः भवति, तथैव अहङ्कारेण अभिभूतः अपि जीवः पीडितः भवति। तस्य हिताय क्रियते दर्पदलनं मोहशान्तये, मोहस्य शान्तये, मोहस्य शान्तिं कर्तुं। मोहः इति शब्दस्य
आत्मविस्मरणम् इत्यर्थः अस्ति। मोहः इति शब्दस्य प्रसिद्धार्थः स एव। तत्र कदाचित् मोहः इति शब्दस्य मूर्च्छा इत्यस्मिन् अर्थेपि प्रयोगं कुर्वन्ति। इत्युक्ते स्वस्य शरीरस्य ज्ञानमेव यस्य न भवति तादृशः खलु मूर्छितः इति उच्यते। तादृशः एव मोहितः इत्यपि उच्यते। इदानीं कश्चित् सः मोहं प्राप्तवान् इत्युक्ते सः मूर्च्छां प्राप्तवान् इत्यर्थः। सः मूर्च्छां प्राप्तवान् इत्यर्थे सः मोहं प्राप्तवान्, सः मोहं गतः इत्यपि प्रयोगं कुर्वन्ति। इत्युक्ते अत्र मोहः इति शब्दस्य आत्मविस्मरणम् इत्यर्थः स्वीकर्तुं शक्यते। तादृशस्य मोहस्य शान्तये, तादृशस्य मोहस्य शान्तिं कर्तुं दर्पदलनं क्रियते। इत्युक्ते दर्पदलनम् इति एतत् काव्यं क्रियते, एतत् काव्यं रच्यते इति। अहङ्काराभिभूतानां भूतानामिव देहिनां हिताय दर्पदलनं क्रियते मोहशान्तये। कुलं कुलं कलयतां मोहान् मिथ्याभिमानिनां लग्नः कोऽयं न जानीमः स्तब्धग्रीवाग्रहग्रहः। इदानीं कुलविषये साक्षात् आरम्भं करोति। इदानीम् अस्मिन् प्रथमे अध्याये कुलस्य विषये इत्युक्ते कुलविषये जनानां यः अहङ्कारः अस्ति तेषां विषये अत्र चिन्तनं करोति। कुलं कुलम् इति ये कलयन्ति, कलयन्ति इत्युक्ते चिन्तयन्ति इत्यर्थः। कलयति इति शब्दस्य गणयति इत्यर्थः अस्ति, तथैव चिन्तयति इत्यपि अर्थः अस्ति। अत्र चिन्तयति इत्यर्थः। एवञ्च कुलं कुलं कलयताम्, कुलं कुलम् इति ये चिन्तयन्ति एवं चिन्तयतां, कलयताम् इति तत्र शत्रुप्रत्ययान्तस्य षष्ठी विभक्तौ बहुवचने रूपमेतत् कलयताम् इति। कलयन् कलयन्तौ कलयन्तः, चिन्तयन् इति यथा तथा तेषां कलयतां। कुलं कुलं कलयतां मोहात् मिथ्याभिमानिनां। ते किमर्थं कुलं कुलम् इति कलयन्ति? मोहात् अपि च मिथ्याभिमानात्। ते मिथ्याभिमानिनः भवन्ति। मिथ्या अभिमानः येषां ते मिथ्याभिमानिनः इत्युक्ते अत्र बहुव्रीहिसमासः न, मिथ्या अभिमानः मिथ्याभिमानः। मिथ्याभिमानः इत्युक्ते वृथाभिमानः इति। इत्युक्ते विना कारणम् अर्थरहितः अभिमानः। अभिमानः इति पुंलिङ्गशब्दः भवति, अतः मिथ्या अभिमानः मिथ्याभिमानः। मिथ्याभिमानः यस्मिन् अस्ति सः मिथ्याभिमानी, तेषां मिथ्याभिमानिनाम् इत्येवमत्र। एवञ्च ये मिथ्याभिमानिनः सन्ति ते कुलं कुलम् इति कलयन्ति। कारणं किं? पुनः मोहः। तेषां लग्नः कोऽयं न जानीमः स्तब्धग्रीवाग्रहग्रहः। तेषां स्तब्धग्रीवः आग्रहग्रहः कोऽयं लग्नः इति वयं न जानीमः। एवं रीत्या तत्र अन्वयः करणीयः। तेषां कश्चन ग्रहः लग्नः इत्युक्ते ते ग्रहेण पीडितः। तत्र शनिना पीडितः अथवा एवं ग्रहैः वयं पीडिताः भवामः खलु, तथा येषोऽपि ग्रहः पीडयति। कः ग्रहः? आग्रहग्रहः इति। अत्रापि पुनः वयं शब्दालङ्कारं द्रष्टुं शक्नुमः। आग्रह ग्रह इत्यत्र। अत्र सर्वत्रापि स्वारस्यं किम् इत्युक्ते अक्षराणां पुनरावृत्तिः तथैव भवति, किन्तु अर्थः तु सम्पूर्णतया भिन्नः। इदानीम् आग्रहः इत्यस्य अर्थः तत्र एवमेव भवेत् इति येषां तत्र जिद् इति वदन्ति खलु हिन्दीभाषायां, तत्र अतः इति पदमस्ति वा संस्कृते?
किमिति हठः हठः इति पदं हठः इति वस्तुतः पदमस्ति, किन्तु आग्रहः इत्यस्मिन् अर्थे तदस्ति वा इति द्रष्टव्यम्। तत्र अत्र एतदपि अन्यदपि एकम् अहं वक्तुम् इच्छामि। अत्र शब्दानाम् अर्थं द्रष्टुं वयं केषाञ्चित् कोशाणाम् आश्रयं प्राप्तुं शक्नुमः। तत्र हिन्दीभाषायाम् आङ्ग्लभाषायां च आप्यकोशः इति प्रसिद्धः अस्ति। एतादृशानां शब्दानाम् अर्थः तत्र प्राप्तुं शक्यते। इत्युक्ते किमर्थं वदामि इत्युक्ते अत्र एतस्मिन् काव्ये बहूनि विनूतनानि पदानि लभ्यन्ते, अग्रेपि लभ्येरन्। अतः कदाचित् तस्य आसक्ति और विश डिसैर आसक्ति किन्तु तत्र आग्रहः इत्युक्ते तत्र केवलम् आसक्तिः इति न, तत्र एवमेव भवेत् इति तत्र चिन्तनं भवति खलु। डिटर्मिनेशन आशा आशा इच्छा न न न न आशा इच्छा इत्येतत् सर्वं सामान्यम्। ओके डिटर्मिनेशन् अपि स्ट्रांग डिसैर ओके इत्युक्ते वयम् एवमेव भवेत् इति वयं चिन्तयामः खलु। being very stubbornly assertive, I think. स्टबर्न् इति वक्तुं शक्यते। आमां Stubbornly. अहं तत्र झटिति पदानि न स्मरामि। स्टबर्न् इति वक्तुं शक्यते। आम्, अथवा पर्सिस्टेण्ट् इति किमपि पदमस्ति खलु, तस्यापि एषः एव अर्थः इति मन्ये। इत्युक्ते कश्चित् किमपि इच्छति चेत् तत् कथञ्चित् प्राप्तव्यमेव इति सः चिन्तयति खलु, तत् अपेक्षितमेव इति चिन्तयति खलु, तादृशः स्वभावः, एषः एव आग्रहः इति अत्र। एवं कुलस्य विषये एतत् कुलं श्रेष्ठम् अथवा एतदेव कुलं श्रेष्ठम् इत्येवं रूपेण यत् चिन्तनं भवति स एव आग्रहः। अत्र सः आग्रहः कीदृशः भवति इत्युक्ते ग्रहरूपः। इत्युक्ते आग्रहरूपः यः ग्रहः अस्ति तेन ग्रहेण एते पीडिताः भवन्ति, के कुलम् इति ये कलयन्ति ते। पुनः सः आग्रहरूपः ग्रहः कीदृशः इत्युक्ते स्तब्धग्रीवः इति। स्तब्धा ग्रीवा यस्य सः स्तब्धग्रीवः इति। स्तब्धः इत्युक्ते स्टिफ् इति अर्थः। इत्युक्ते किञ्चिदपि तत् फ्लेक्सिबल् नास्ति। एतत् कस्य लक्षणम् इत्युक्ते स्तब्धत्वं वस्तुतः ये अन्येषां वचनं न शृण्वन्ति, किञ्चिदपि अन्यथा न चिन्तयन्ति, अन्यथा इत्युक्ते स्वस्य चिन्तनं यदस्ति तस्मात् भिन्नरीत्या किञ्चिदपि न चिन्तयन्ति, एतदेव समीचीनम् इति चिन्तयन्ति, तादृशः स्वभावः यः अस्ति तादृशान् उद्दिश्य एषः शब्दः प्रयुज्यते। ते स्तब्धग्रीवाः भवन्ति इति। इत्युक्ते किञ्चिदपि नताः न भवन्ति इति। स्तब्धग्रीवः इत्यस्य अर्थः इत्युक्ते तेषां ग्रीवा स्तब्धा, तेषां ग्रीवा स्टिफ् भवति इत्यस्य अर्थः कः? ते अवनताः न भवन्ति कदापि, इत्युक्ते अन्यत् किमपि नाङ्गीकुर्वन्ति इति। अतः एतत् एकं सुन्दरं पदं यत्र कुत्रापि उपयोक्तुं शक्यते अस्माकं संस्कृतप्रयोगेपि। सः स्तब्धग्रीवः इत्युक्ते यत् सः चिन्तयति तद्विहाय अन्यत् किमपि सः नैव अङ्गीकरोति इति। अन्यस्य वचनं किञ्चिदपि न शृणोति, तादृशः इति। तादृशः भवति एषः आग्रहरूपः ग्रहः, येन एते पीडिताः सन्ति। एवञ्च तेषां एतादृशः कश्चन ग्रहः तेषां लग्नः इति, संलग्नः अस्ति इति। इत्युक्ते एतादृशः कश्चन ग्रहः तान् गृहीतवान् अस्ति। कीदृशः सः ग्रहः इति वयं न जानीमः। कोऽयं ग्रहः तेषां लग्नः इति वयं न जानीमः। कोऽयं ग्रहः इत्युक्ते कीदृशः एषः आग्रहः तेषाम् इति वयं न जानीमः। इत्युक्ते किमर्थं ते आग्रहम् एवं कुर्वन्ति इति वयं न जानीमः इति।
एवञ्च कुलं कुलं कलयतां मोहात् मिथ्याभिभाषिणां क्षम्यतां मिथ्याभिमानिनां लग्नः कोऽयं न जानीमः स्तब्धग्रीवाग्रहः ग्रहः। अत्र स्तब्धग्रीवाग्रहः ग्रहः इत्यत्र विग्रहवाक्यम् एवं भवितुमर्हति। आग्रहः एव ग्रहः आग्रहः ग्रहः इति आदौ तत्र समासः करणीयः। ततः परं स्तब्धा ग्रीवा यस्य सः स्तब्धग्रीवः इति तत्र समासः करणीयः, बहुव्रीहिसमासः। स्तब्धा ग्रीवा यस्य सः स्तब्धग्रीवः इति बहुव्रीहिसमासः। आग्रहः एव ग्रहः आग्रहग्रहः इति तत्र कर्मधारयसमासः एव। पुनः इदानीं शब्दद्वयं प्राप्तं खलु, तयोः पुनः समासः करणीयः। स्तब्धग्रीवः एव स्तब्धग्रीवः आग्रहग्रहः स्तब्धग्रीवाग्रहग्रहः। पुनः अत्र कर्मधारयसमासः एव। एवम् आग्रहरूपग्रहेण एते पीडिताः सन्ति इति। अनन्तरं कुलस्य कमलस्येव मूलमन्विष्यते यदि दोषपङ्कप्रसक्तान्तस्तदावश्यं प्रकाशते। कुलस्य कमलस्य कुलस्य मूलं यदि अन्विष्यते तर्हि तत् कमलस्य इव, कमलस्य मूलान्वेषणमिव। कमलस्य मूलान्वेषणं कुलस्य मूलान्वेषणं किं तत्र साम्यम् इति चेत् दोषपङ्कप्रसक्तान्तः, तस्य अन्तः दोषरूपपङ्केन प्रसक्तः। तत्र कमलस्य अन्तः इत्युक्ते तत्र मूलस्य अन्वेषणं कुर्वन्तः गच्छामः चेत् तत्र अन्ते यत् प्राप्नुमः तत् तत्र पङ्के निमग्नं भवति। कमलं तु पङ्के खलु जायते, अत एव पङ्कजम् इत्युच्यते। अथ तत्र तस्य मूलम् एवम् अन्विष्य गच्छामः चेत् अन्ते वयं कुत्र पश्यामः? तस्य मूलं पङ्के पश्यामः। तथैव कुलस्य मूलम् अन्विष्यन्तः यदि वयं गच्छामः तर्हि अन्ते किं प्राप्नुमः? तस्य कुलस्य अन्तम् इत्युक्ते मूलं प्रति गच्छामः चेत् अन्तं। यथा तत्र कमलस्य मूलं प्रति गच्छामः चेत् अन्तम् इत्युक्ते यावत्पर्यन्तं वयं गन्तुं शक्नुमः तावत्, तत् पङ्के निमग्नं भवति। तथैव कुलस्यापि यदि मूलं प्रति वयं गच्छामः चेत् तर्हि तत् दोषरूपे पङ्के निमग्नं भवति। इत्युक्ते कुलस्य मूले यस्य कस्यापि कुलस्य मूले कश्चन दोषः भवत्येव इति। यस्य कस्यापि कुलस्य मूलम् अत्यन्तम् उत्कृष्टम् इति न भवति। तस्मिन् कुले कश्चित् महापुरुषः जातः स्यात्, किन्तु तेन कारणेनैव तत् कुलं श्रेष्ठम् इति उक्तं चेत् तस्य कुलस्य मूलं कदाचित् दोषयुक्तमेव स्यात्। तत् कथम् इति तत्र द्वित्राणि उदाहरणानि अग्रे सः दर्शयति, तदा एव वयं पश्यामः। एवञ्च कुलस्य कमलस्येव मूलमन्विष्यते यदि दोषपङ्कप्रसक्तान्तः, तस्य अन्तः दोषरूपपङ्के प्रसक्तः इत्युक्ते तत्र निमग्नः इति। तदावश्यं प्रकाशते, तदा अवश्यम् इति कृतं चेत् तदावश्यम् इति भवति। तथैव अत्र करणीयमिति भाति। तदा अवश्यं प्रकाशते। सत्यं। तदा इत्युक्ते यदा तत्र मूलस्य अन्वेषणं क्रियते तदा तस्य अन्तः दोषपङ्कप्रसक्तः एव प्रकाशते इति। इत्युक्ते दोषरूपे पङ्के निमग्नः एव सः दृश्यते, अन्ततो गत्वा तस्य मूलं तत्रैव दृश्यते इति कुलस्य कमलस्य च तत्र साम्यं दर्शयति। कमलं बहिः द्रष्टुम् अतीव सुन्दरं चेदपि तस्य मूलं पङ्के निमग्नं, तथैव कुलं यद्यपि कुलं द्रष्टुम् अतीव महत् इति दृश्यते, अतीव श्रेष्ठम् इति दृश्यते, तथापि तस्य मूलं कस्मिंश्चित् दोषे निमग्नं भवति इति तात्पर्यम् एतस्य।
अस्तु, अत्र सन्देहाः सन्ति चेत् प्रष्टुमर्हन्ति इदानीं। महोदय एकः अस्ति महोदय हा, अत्र एकवारं हृतोत्सेकाय चेतसः हा, तत् फ्रेस् अर्थं वदतु महोदय कृपया। हा, का पृच्छति? हृतोत्सेकाय चेतसः सेकेण्ड् श्लोकम्। का पृच्छति? नाम किं भवत्याः? मम नाम शिरीषा महोदय, शिरीषा। अस्तु, पूर्वं या कक्षा आसीत् तत्र नासीत् खलु? इत्युक्ते रामायणस्य कक्षायां भवती नासीत् न खलु? न न न न महोदय, अहं प्रथमवारम् आगच्छामि। अस्तु अस्तु, तत्र किं विग्रहवाक्यम् अपेक्षितं वा? विग्रहवाक्यं and meaning also महोदय। तत्र दर्शयतु महोदय, एकवारं दर्शयतु। सेकेण्ड् श्लोकं, सेकेण्ड् लैन्। तदेव हृतोत्सेकाय हृतोत्सेकाय चेतसः। तत्र उत्सेकः इति शब्दस्य अहङ्कारः इति अर्थः। कस्य अहङ्कारः? चेतसः अहङ्कारः। चेतसः इत्युक्ते मनसः। चेतः, मनः, चित्तम् इत्येतानि समानार्थकानि। अतः चेतः इत्युक्ते मनः इति अर्थः। तर्हि चेतसः इत्युक्ते मनसः। चेतसः यः उत्सेकः, चेतसः यः अहङ्कारः, सः हृतः इत्युक्ते अपहृतः, निवारितः। येन, केन निवारितः इत्युक्ते विवेकेन निवारितः। अतः विवेकः हृतोत्सेकः। अत्र इदानीम् अस्माभिः बहुव्रीहिसमासः करणीयः। हृतः, उत्सेकः, येन सह हृतोत्सेकः। तत् उत्सेकः कस्य इत्युक्ते चेतसः इति तत् भिन्नपदेन उक्तं। तत्र वयं केवलं एतत् पदं स्वीकुर्मः चेत् हृतः, उत्सेकः, येन सह हृतोत्सेकः। येन इत्युक्ते केन? विवेकेन। अतः हृतोत्सेकः विवेकः। ओके ओके, आं महोदय, धन्यवादः। हृतः इति तत्र हरति इति यत् प्रसिद्धं क्रियापदमस्ति, तस्य क्तप्रत्ययान्तरूपम्। धन्यवादः महोदय। Mahodaya, can you tell the Prashanta Shesha Vignaya once more? How the Vigraha Vakyam is written? Prashanta Shesha Vignaya. अशेषाः विघ्नाः, अशेष विघ्नाः। अशेषाः इत्युक्ते सर्वे, समग्राः इत्यर्थः। अशेषः इत्युक्ते समग्रः, सर्वे इति। एवञ्च अशेषाः विघ्नाः, अशेष विघ्नाः। अशेष विघ्नाः येन प्रशान्ताः इत्युक्ते येन विवेकेन सर्वे विघ्नाः प्रशान्ताः। सर्वेषां विघ्नानां प्रशान्तिः भवति, सर्वेषां विघ्नानां शान्तिः भवति, सः इत्यर्थः। अतः प्रशान्ताः अशेषविघ्नाः येन सह प्रशान्ताशेषविघ्नः। बहुव्रीहिसमासः अत्रापि। अस्तु महोदय। तत्र अशेषाः विघ्नाः इत्यत्र कर्मधारयसमासं कुर्मः आदौ, अनन्तरं प्रशान्ताः अशेषविघ्नाः येन सह इत्येवं बहुव्रीहिसमासं कुर्मः। अस्तु महोदय, धन्यवादः।
अन्ये केपि प्रष्टुम् इच्छन्ति वा? కులస్య కమలం అది కొద్దిగా ఇంకోసారి చెప్పండి. कुलस्य कमलस्य तत्र कुलस्य कमलस्य च साम्यं वदन्ति। రూపక किं साम्यम् इत्युक्ते कुलस्य मूलं यदि वयम् अन्विष्य गच्छामः तर्हि तत्र मूले किमपि दोषं वयं पश्यामः। कथम् इत्युक्ते तत्र कमलं यदि वयं बहिः पश्यामः अथवा आपाततः यदा वयं पश्यामः कमलं सुन्दरमेव दृश्यते, किन्तु कमलस्य मूलम् अन्विष्य यदि वयं गच्छामः तस्य रूट् यदस्ति तस्य अन्वेषणं कृत्वा गच्छामः चेत् अन्ते किं प्राप्नुमः? तत्र तत् पङ्के निमग्नं, पङ्केन सह युक्तम् इति वयं पश्यामः। तदेव साम्यं तयोः मध्ये। अतः कमलस्य इव कुलस्यापि तत्र किमुक्तं मूलं यदि अन्विष्यते तर्हि तस्य मूलस्य अन्ते अन्तं दोषे निमग्नं भवति, दोषेण सह युक्तं भवति। कुलस्यापि मूलं यदि अन्विष्य गच्छामः तर्हि तस्य मूलं केनापि दोषेण युक्तं भवति इति तात्पर्यम् एतस्य। ఓకే, థ్యాంక్ యూ. అంటే వెతుకుతే తప్పకుండా దొరుకుతుంది అన్నట్టు. కాదు, किमिति? వెతికితే దొరకటం కాదు. కమలము పైన ఎంత అందంగా ఉన్నా దాని రూట్ బురదలో ఉన్నట్టు కులం కూడా పైకి ఎంత గొప్పగా మనం చెప్పుకున్నా కానీ దాని మూలము వెతుక్కుంటూ వెళ్తే ఏదో ఒక దోషం కనిపిస్తుంది అని. ఆ దోషాలు ఏంటి అనేది ఈ రాబోయే శ్లోకాలలో ఉంటాయని చెప్పారు. వివేకం ద్వారా తెలుస్తుంది. ఓకే. ఓకే, థ్యాంక్ యూ మహోదయ. మహోదయ हा మహోదయ ఇది हा సంసార వ్యతిరేకాయ हा అర్థం కిం మహోదయ? సంసారాతిరేకాయ संसारस्य व्यतिरेकः इत्युक्ते संसारस्य विरोधी इति। विवेकः संसारस्य विरोधी इत्युक्ते सन्यासं न श्रेष्ठम् उच्यते वा? सन्यासः एव इति न, तत्र संसारः इति यदा उच्यते तदानीं प्रायेण यत् कष्टमस्ति यत् दुःखमस्ति तादृशैः युक्तः प्रपञ्चः, तादृशैः युक्तं जगत् इत्यर्थे संसारः इति शब्दस्य प्रयोगः क्रियते। तादृशस्य संसारस्य विरोधी इत्युक्ते तात्पर्यं किं? संसारे विद्यमानेभ्यः कष्टेभ्यः अथवा संसारे विद्यमानेभ्यः दुःखेभ्यः यः अस्मान् बहिरानयति अथवा यः अस्मान् मोचयति तादृशः अस्ति विवेकः इति। ओके ओके, अस्तु महोदय। यतोहि तत्र वेदान्तेऽपि अन्ततो गत्वा एतत् ज्ञानादेव भवति खलु, ज्ञानेनैव संसारात् मुक्तिर्भवति। మాయని డిస్పెల్ చేసి ట్రూ రియాలిటీ ట్రూత్ చూపిస్తుంది అన్నమాట, అర్థం అన్నట్టు. కష్టాల నుంచి బయటపడేయగలదు అంటే మేబీ యూ విల్ గెట్ ద ధైర్యం, the strength to overcome these things which are in the family life. महोदय, षष्ठे श्लोके लग्नः इति पदस्य अर्थः पुनः एकवारं वदति वा? लग्नः इत्युक्ते तत्र आगत्य गृहीतः इति। तत्र ग्रहः यथा अस्मान् गृह्णन्ति तथैव एषोऽपि ग्रहः अस्मान् एतान् गृहीतवान् अस्ति इति। ग्रहणे लग्नः इव? हा न लगति इति क्रियापदं तत्र, तस्य प्रत्यन्तं रूपं लग्नः इति। साधारणतया निमग्नः इति वदामः खलु, लग्नः इत्युक्ते तस्मिन् अर्थे? न लग्नः इत्युक्ते तत्र आगत्य किं वक्तव्यं, तत्र आगत्य पट्टुकुन्न, हा तदेव
इत्युक्ते एतेन ग्रहेण एते गृहीताः सन्ति इति। अस्तु अवगतं महोदय, धन्यवादः। एषः ग्रहः आगत्य एतान् गृहीतवान् अस्ति। न ग्रहः कदाचित् उत्तममपि कर्तुं अर्हति, किन्तु अत्र वयं ग्रहेण पीडिताः भवामः खलु, तत् मनसि निधाय एषः वदति। यथा ग्रहेण वयं पीडिताः तथा आग्रहरूपग्रहेण एते पीडिताः सन्ति। आग्रहरूपः ग्रहः एतान् गृहीतवान् अस्ति इति। तावदेव खलु? आम्। इतोपि सन्ति चेत् अग्रे अग्रिमकक्षायामपि प्रष्टुं शक्नुवन्ति। सुमा भगिनी किमपि अस्ति वा? सुमा चन्द्रमौळि भगिनी। अस्तु, तर्हि समापयामः वा? अस्तु महोदय। तर्हि शान्तिमन्त्रं महोदय, धन्यवादः महोदय। तर्हि शान्तिमन्त्रं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। अस्तु, शुभरात्रिः सर्वेभ्यः। धन्यवादः महोदय। अग्रिमसप्ताहे मिलामः। धन्यवादः महोदय।